भक्तों, सावधान हो जाओ, क्योंकि यह पंचमुखी हनुमान जी का साधारण स्तुति पाठ नहीं है। यह वह जागृत रक्षक संहिता है जो केवल चुने हुए लोगों तक ही पहुंचती है। जिस क्षण यह दिव्य शब्द तरंग आपके कानों में प्रवेश करती है, उसी क्षण हनुमान जी की पंच दिशात्मक चेतना आपके चारों ओर सक्रिय हो जाती है। यह मंत्र नहीं, यह हनुमान जी का जीवित प्रहरी है। जब यह कवच सक्रिय होता है तो सबसे पहले अदृश्य लोक में हलचल मचती है। जो शक्तियां आपके भाग्य को रोक रही थीं, जो लोग आपके पतन की कामना कर रहे थे और जो तांत्रिक दृष्टि से आपको बांधने का प्रयास कर रहे थे, उन सभी के मार्ग उसी पल अवरुद्ध हो जाते हैं। पूर्व मुख से उठती है वह दैवी ज्वाला जो आपके मन में छिपे भय, स्वप्न दोष और आत्मिक कमजोरी को भस्म कर देती है। दक्षिण मुख से प्रकट होती है महावीर की वह अपराजेय शक्ति जो आपके विरोधियों की बुद्धि को भ्रमित कर देती है और उनके षड्यंत्र उनके ही जीवन में उलझा देती है। पश्चिम मुख से प्रवाहित होती है जीवनदायिनी ऊर्जा जो पुराने रोग, अचानक आने वाली दुर्घटनाएं और शरीर की दुर्बलता को जड़ से उखाड़ फेंकती है। उत्तर मुख से टूटती हैं वे अदृश्य जंजीरें जो तंत्र, टोना, बुरी नजर और काली साधनाओं से बनाई गई थीं। जो बांध रहा था वही स्वयं बंध जाता है। और ऊर्ध्व मुख से उतरता है वह दिव्य आदेश जिसके बाद आपके ऊपर कोई भी नकारात्मक शक्ति सीधा आक्रमण करने का साहस नहीं कर पाती। भक्तों, जो व्यक्ति इस पंचमुखी हनुमान रक्षक मंत्र को नियम, संयम और मौन भाव से श्रवण करता है, उसके जीवन से अचानक वे लोग दूर होने लगते हैं जो केवल ऊर्जा चूसने आए थे। रातों की बेचैनी शांत होने लगती है, बार बार आने वाले अपशकुन रुक जाते हैं और भाग्य के बंद द्वार अपने आप खुलने लगते हैं। याद रखो, यह मंत्र तभी कार्य करता है जब मन में छल न हो और श्रद्धा में कोई संदेह न हो। इसलिए अभी सब कुछ छोड़कर मन को स्थिर करो, श्वास को शांत करो और 108 बार इस दिव्य कवच का श्रवण करो, क्योंकि जब पंचमुखी हनुमान जी खड़े होते हैं तो रोग, भय और शत्रु तीनों एक साथ पराजित होते हैं। जय महावीर, जय पंचमुखी हनुमान। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतंत्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतंत्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतंत्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतंत्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतंत्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं। उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं। उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं। उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं। उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं। उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं। उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं। उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं। उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं। उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं। उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय। स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं। उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय। पवन पुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं। उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय। स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ओम हनुमते फट फट स्वाहा। ओम नमो भगवते महाबल पराक्रमाय पवन पुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं। उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय। पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते। यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा। ॐ नमो भगवते महाबलपराक्रमाय पवनपुत्राय महावीराय रुद्रावताराय हनुमते यत् कृतं यत् प्रयुक्तं यत् संस्थापितं उल्टतन्त्रम् उल्टयागम् उल्टकर्म समुत्थितं तत्सर्वं प्रत्यावर्तय प्रत्यावर्तय स्वमूलं नाशय नाशय रुद्रशक्त्या दह दह। ॐ हनुमते फट फट स्वाहा।